पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूवा। सर्वेभ्यः स्वागतं, सर्वेभ्यः कालिदास दिनस्य शुभाशंसाः वितरामि। अद्य वयं मतुप् प्रत्ययं पठामः। मतुप् नाम युक्तः इति अर्थे प्रयुज्यते। मतुप् नाम युक्तः, तेन युक्तः, तेन पूर्णः इति अर्थे मतुप् प्रत्ययः। एषः प्रत्ययः नामप्रत्ययः अस्ति, केवलं नामपदानाम् उपरि आगच्छति। नामपदानि तत्रापि गुणवाचकानि भवेयुः। यथा वयं धनं, धनयुक्तः किं वदामः? धनयुक्तः इत्यर्थे किं वदामः? धन अधिकं, मतुप् धन अधिकं, मतुप्। मतुप् नाम एतस्य अर्थः अस्ति मान् अथवा वान्, धनवान् इति भवति। धन अधिकं मतुप् धनवान्, धनवान्, धनम् अस्य अस्ति इति धनवान्, धनेन युक्तः धनवान् इति भवति। धनम् अत्र सर्वदवान् इति नास्ति। एवं शक्ति, एवमेव गुणवान्। अन्यत् उदाहरणानि पश्यामः। गुण अधिकं मतुप् गुण अधिकं मतुप् किं भवति? गुणवान्, गुण अधिकं मतुप् गुणवान्। अत्र भवद्भिः द्रष्टव्यं गुण धन अत्र किमस्ति? आवर्णः अस्ति। अकारान्तशब्दाः यदा मतुप् प्रत्ययान्ताः भवन्ति तदानीं किं भवति? वान् इति भवति। तदेव यदि शक्ति, पश्यन्तु, शक्ति अधिकं मतुप्, एवमेव बुद्धि, अधिकं मतुप् यदा भवति तदानीम् अत्र किमस्ति? इकारान्तः अस्ति, शक्ति बुद्धि इति। तदानीं किं भवति? बुद्धिवान् न भवति, शक्ति मान्, बुद्धिमान् इति भवति। तदानीं यदा इकारान्तः भवति तदानीं मान् इति भवति। धन अधिकं मतुप् धनवान्, गुण अधिकं मतुप् गुणवान्, शक्ति अधिकं मतुप् शक्तिमान्, बुद्धि अधिकं मतुप् बुद्धिमान् इति भवति। अत्र कः प्रत्ययः भवति? मतुप् प्रत्ययः भवति। एतस्य अर्थः धनयुक्तः, गुणयुक्तः, शक्तियुक्तः, बुद्धियुक्तः इति भवति। एतस्य मूलं कथं भवति इति वयं किञ्चित् पश्यामः। एतत् भवन्तः ज्ञातवन्तः, यथा धन अधिकं मतुप् तेन किं भवति? धनवत्,
इति भवति धनवत् इति भवति तदेव किं भवति पुल्लिंगे स्त्रीलिंगे नपुंसकलिंगे नपुंसकलिंगे किं भवति इति वयम् इदानीं पश्यामः यथा धनवत् किं भवति धनवान् धनवान् इति पुल्लिंगे धनवती इति स्त्रीलिंगे धनवत् इति नपुंसकलिंगे भवति एवमेव गुणवान् गुणवती गुणवत् इति भवति एवमेव मतिमान् इकारान्तः आगतः मतिमति मतिमत् अवगतम् एवमेव बुद्धिमान् बुद्धिमती बुद्धिमत् इति नपुंसकलिङ्गे भवति एते ध्यातव्यं ध्यानेन शृण्वन्तु सर्वदा एतानि पदानि विशेषणानि भवति धनवान् पुरुषः धनवती महिला धनवत् नपुंसकलिङ्गम् अवगतम् एवमेव गुणवान् पुरुषः अत्र गुणवान् शब्दः कथं चलति भवान् भवान् भवन्तौ भवन्तः गुणवान् गुणवन्तौ गुणवन्तः इतिवत् चलति धनवती शब्दः नदी शब्दवत् नदी नद्यौ नद्यः धनवती धनवत्यौ धनवत्यः धनवत् शब्दः जगत् शब्दवत् प्रचलति जगज्जगति जगन्ति जगज्जगति जगन्ति एतावत् प्रचलति अर्थात् धनवान् नाम धनेन युक्तः पुरुषः धनवती नाम धनेन युक्ता स्त्री धनवत् नाम धनेन युक्तं यत्किञ्चित् तद्भवति धनवत् इति एवं मतुप्रत्ययः अस्ति नामप्रत्ययः गुणवाचकानां शब्दानाम् उपरि मतुप्रत्ययः आगच्छति शब्दः प्रयोगः शब्देन सह यदा मतुप्रत्ययः मिलति तदानीं मूलं धनवत् गुणवत् मतिमत् बुद्धिमत् इत्यादीनि पदानि सिद्ध्यन्ति धनवान् धनादिकं मतु पुल्लिङ्गे धनवान् धनवती धनवत् गुणवान् गुणवती गुणवत् मतिमान् मतिमती मतिमत् बुद्धिमान् बुद्धिमती बुद्धिमत् इति एतादृशानि शब्दानि लभ्यन्ते एतम् एतत् किं भवति मतुप्रत्ययः भवति भवन्तः ज्ञातवन्तः इति अहं चिन्तयामि यः कोऽपि संशयः अस्ति चेत् भवन्तः अग्रे प्रष्टुं शक्नुवन्ति यथा भवन्तः जानन्ति बुद्धिमान् बुद्धिमती बुद्धिमान् बुद्धिमती बुद्धिमान् बालकः बुद्धिमती बालिका अवगतम् एवं बुद्धिमान् बालकः बुद्धिं भवान् भवन्तौ भवन्तः बुद्धिमन्तौ बालकौ बुद्धिमन्तः बालकाः बुद्धिमती बालिका बुद्धिमत्यौ बालिके बुद्धिमत्यः बालिकाः
जगज्जगति जगन्ति बुद्धिमत् फलम् बुद्धिमत् पुस्तकम्। बुद्धिमति जगज्जगति बुद्धिमति पुस्तके बुद्धि जगज्जगति जगन्ति बुद्धिमन्ति पुस्तकानि इत्यादि रूपेण पुल्लिंगे स्त्रीलिंगे प्रचलति। यदि भवन्तः एतस्य शब्दं ज्ञातुम् इच्छन्ति भवत् शब्दवत् बुद्धिमान् शब्दः बुद्धिमान् बुद्धिमन्तौ बुद्धिमन्तः बुद्धिमन्तं बुद्धिमन्तौ बुद्धिमतः बुद्धिमता बुद्धिमद्भ्यां बुद्धिमद्भिः बुद्धिमते बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमतः बुद्धिमद्भ्यां बुद्धिमद्भ्यः बुद्धिमतः बुद्धिमतोः बुद्धिमतां बुद्धिमति बुद्धिमतोः बुद्धिमत्सु। हे बुद्धिमान् हे बुद्धिमन्तौ हे बुद्धिमन्तः इति पुल्लिङ्गे चलति। बुद्धिमती बुद्धिमत्यौ बुद्धिमत्यः गुणवतीं गुणवत्यौ गुणवतीः गुणवत्या गुणवतीभ्यां गुणवतीभिः गुणवत्यै गुणवतीभ्यां गुणवतीभ्यः गुणवत्याः गुणवतीभ्यां गुणवतीभ्यः गुणवत्याः गुणवत्योः गुणवतीनां गुणवत्यां गुणवत्योः गुणवतीषु इति शब्दः स्त्रीलिङ्गे प्रचलति। एवं भवन्तः मतुप्रत्ययं जानन्तु। यदा यदा उदाहरणानि पाठे आगच्छन्ति तदानीं वयं पश्यामः। धन्यवादाः।